अथ चतुर्विंशो अध्याय श्री बामन पुराण अथ चतुर्विंशो अध्याय ऋषय उचु देवानां बुहिना कर्म यद्वृतास्ते पराजिता कथम देवाधिदेवोऽसौ विष्णुर्बामनतां गतः लोमहर्षणो उवाच बलिमंस्तं सचैं बलिसंस्तं च त्रैलोक्यं दृष्ट्वा देवः पुरन्दरः मेरुप्रस्थं ययौ शक्रः स्वमातुर्निलयं शुभं समीपं प्राप्य मातुश्च कथयामास तां गिरम् आदित्यास्य यथा युद्धे दानवेन पराजितः अदितिरो उवाच यद्देवं पुत्रपूयुष्माभिर्न शक्यो हन्तुमाहवे बलिर्विरोचन सुतः सर्वैश्चैव मरुद्गणे सहस्रशिरसा शक्यः केवलं हन्तुमाहवे तेनैकेन सहस्राक्ष्या न सहन्येन शक्यते तद्वद् पृच्छामि पितरं कश्यपं ब्रह्मवादिनं पराजयार्थं दैत्यस्य बलेस्तस्य महात्मनः ततो दित्या सहसुराः सम्प्राप्ताः कश्यपान्तिकं तत्रापश्यन्त मारीचं मुनिं दीप्त तपोनिधिम् आद्यं देवगुरुं दिव्यं प्रदीप्तं ब्रह्मवरचसा तेजसा भास्करा कारम स्थितमग्नि शिखोपमं न्यस्तदण्डं तपोयुक्तं बद्धकृष्णाजिनां वरं बल्कलाजिन संवितं प्रदीप्तमिव तेजसा हुताशमिव दीप्यन्तमाज्यगन्धपुरस्कृतं स्वाध्यायवन्तं पितरं वपुष्मन्तमिवानलम् ब्रह्मवादी सत्यवादी सुरासुर गुरुं प्रभुं ब्राह्मण्या प्रतिमं लक्ष्म्या कश्यपं दीप्त तेजसं यः स्रष्टार सर्वलोकानां प्रजानां पतिरुत्तमः आत्मभाव विशेषेण तृतीयो यः प्रजापतिः अथ प्रणम्यते वीरः सहादित्यासुरसवः ऊचु प्राञ्जलयः सर्वे ब्रह्माणमिव मानसः अजेयो युधिशक्रेण बलिर्दैत्यो बलाधिकः तस्मात् विधत्तान श्रेयो देवानां पुष्टिवर्धनं श्रुत्वा तु वचनं तेषां पुत्राणां कश्यप प्रभो अकरोद्गमने बुद्धिं ब्रह्मलोकाय लोककृत कश्यप उवाच शक्र गच्छाम सदनं ब्रह्मणः परमाद्भुतं तथा पराजयं सर्वे ब्रह्मणः ख्यातमुद्यतः सहादित्या ततो देवा यातः काश्यपमाश्रमं प्रस्थिता ब्रह्मसदनं महर्षिगणसेवितं ते मुहूर्तेन सम्प्राप्ता ब्रह्मलोकं सुवरचस दिव्यै कामगमैर्यानैर्यथार्हैस्ते महाबलाः ब्रह्माणं द्रष्टुमिच्छन्तस्तपो राशिनमव्ययम् अद्य गच्छन्त विस्तीर्णां ब्रह्मणः परमां सभां षट्पदोद्गीतमथुरा मधुरां सामगहि समुदीरितां श्रेयस्करी ममित्राग्निं दृष्ट्वा सं जहरिसोस्तदा ऋचो बह्री च मुखैश्च प्रोक्ताः क्रमपदाक्षराः शुश्रुभुर्विबुध व्याघ्रा विततेषु च कर्मसु यज्ञविद्याः वेदविदः पदक्रमविदस्तथा स्वरेण परमर्षीणां सावभूव प्रणादिता यज्ञसंस्थवविदभिश्च शिक्षाविदभिस्तथा द्विजैः छन्दसाञ्चैव चार्थज्ञैः सर्वविद्याविशारदैः लोकायतिकमुखैश्च शुश्रुः स्वरमेरितं तत्र तत्र च विप्रेन्द्रा नियतः संसितव्रतः जप होमपरा मुख्या ददृशुः कश्यपात्मजः तस्यां सभायामास्ते स ब्रह्मालोकपितामहः सुरासुरगुरुः श्रीमान् विद्या वेदमायया उपासन्त च तत्रैव प्रजानां पतयः प्रभुम् दक्षः प्रचेतः पुलः मरीचिश्च द्विजोत्तमः भृगुरात्रिर्वसिष्ठस्य गौतमो नारदस्तथा विद्यास्तथान्तरिक्षं च वायुस्तेजो जलं महि शब्दस्पर्शश्च रूपं च रसो गन्धरस्तथैव च प्रकृतिश्च विकारश्च यचान्यत्कारणं महद् साङ्गोपाङ्गाश्च चत्वारो वेदालोकपतिस्तथा नयाश्च कृतवश्चैव सङ्कल्पः प्राण एव च एते चान्ये च बहवः स्वयम्भूवमुपासते अर्थो धर्मश्च कामश्च क्रोधो हर्षश्च नित्य शुक्रो बृहस्पतिश्चैव संवर्तोऽथ बुधस्तथा शनैश्चरश्च राहुश्च ग्रहाः सर्वे व्यवस्थिताः मरुतो विश्वकर्मा च बसवश्च द्विजोत्तमः दिवाकरश्च सोमश्च दिवारात्रिस्तथैव च अर्धमासाश्च मासाश्च ऋतवश्च संस्थिताः तां प्रविश्य सभां दिव्यां ब्रह्मणः सर्वकामिकां कश्यपस्त्रिदश हि सार्धं पुत्रैर्धर्मधृताम्बरः सर्वतेजोमयीं दिव्यां ब्रह्मर्षि गणसेवितां ब्राह्म्याः श्रिया सेव्यमाना मचिन्त्यां विगत ब्रह्माणं प्रेक्षते सर्वे परमासनमास्थितं शिरोभिः प्रणता देवं देवा ब्रह्मर्षिभिः सह ततः प्रणम्य चरणौ नियतः परमात्मनः विमुक्ताः सर्वपापेभ्यः शान्ता विगतकलमसः दृष्ट्वा तु तान् सुरान् सर्वान् कश्यपेन सह गतान् आह ब्रह्मा महातेजा देवानां प्रभुरीश्वरः इति श्रीवामनं पुराणे चतुर्विंशोऽध्याय श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे पिब स्वामृतमेतदेव गोविन्द दामोदर माधवेति गोविन्द गोविन्द हरे मुरारे गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द रथाङ्गपाणे गोविन्द दामोदर माधवेति।